अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदार्थसङ्ग्रहे क्रमप्राप्तः 39 वर्गः। तत्र यादवप्रकाशमतस्य तृतीयस्य समालोचनम्। द्वैताद्वैतवादरूपेण प्रसिद्धस्य तस्य यादवप्रकाशमतस्य समालोचनम्। विवशमशुभस्यास्पदमिति परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढम्। तृतीयं मतं विवशमशुभस्यास्पदमिति। तत्र आदौ तद्घट्टस्य पारायणं तत्प्रघट्टस्य। तृतीयेऽपि पक्षे जीवब्रह्मणोः भेदवदभेदस्य च अभ्युपगमात् तस्य च तद्भावात् सौभरिभेदवत् स्वावतारभेदवच्च सर्वस्य ईश्वरभेदत्वात् सर्वे जीवगता दोषाः तस्यैव स्युः। एतदुक्तं भवति ईश्वरः स्वरूपेण सुरनरतिर्यक्स्थावरादिभेदेन अवस्थित इति तदात्मकत्ववर्णनं क्रियते। तथा सति घटशरावादिगतान्युदकाहरणादीनि सर्वकार्याणि यथा तस्यैव भवन्ति एवं सर्वजीवगतसुखदुःखादि सर्वमीश्वरगतमेव स्यादिति। घटकनकादिसंस्थान अनुपयुक्तमृद्रव्यं यथा कार्यान्तरानन्वितम् एकमेव सुरपशुमनुजादिजीवत्वानुपयुक्तेश्वरः सर्वज्ञः सत्यसङ्कल्पत्वादिकल्याणगुणाकर इति चेत् सत्यं स एवेश्वरः एकांशेन कल्याणगुणाकरः स एव अन्येनांशेन हेयगुणाकर इत्युक्तं। द्वयोरंशयोः ईश्वरत्वाविशेषात्। द्वावंशौ व्यवस्थितमिति चेत् कस्तेन लाभः? एकस्यैव एकेनांशेन नित्यदुःखित्वात् अंशान्तरेण सुखित्वमपि न ईश्वरत्वाय कल्पते। यथा देवदत्तस्य एकस्मिन् हस्ते चन्दनपङ्कानुलेपः केयूरकटकाङ्गुलीयक अलङ्कारः तस्यैव अन्यस्मिन् हस्ते मुद्गराभिघातः कालानलज्ज्वालानुप्रवेशश्च तद्वदेव ईश्वरस्य स्यादिति ब्रह्माज्ञानपक्षादपि पापीयानयं भेदाभेदपक्षः। अपरिमितदुःखस्य पारमार्थिकत्वात् संसारिणाम् अनन्तत्वेन दुस्तरत्वाच्च। तस्मात् विलक्षणोऽयं जीवांश इति चेत् आगतो हि तर्हि मदीयं पन्थानम्। ईश्वरस्य स्वरूपेण तादात्म्यवर्णने स्यादयं दोषः। आत्मशरीरभावेन तादात्म्यप्रतिपादने न कश्चित् दोषः। प्रत्युत
निखिल नियमनादि महानयं नियमनादिः महानयं गुणगणः प्रतिपादितो भवति सामानाधिकरण्यं च सौव्यवं मुख्यवृत्तम्। तृतीयेऽपि पक्षे इत्यारभ्य तृतीयः पक्षः यादवप्रकाशपक्षः स च पक्षः द्वैताद्वैतपक्षः। जीवब्रह्मणोः भेदोऽपि अस्ति अभेदोऽपि अस्ति, नाम भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः इत्येवं रूपेण स्वभावतः एव परमात्मना सह प्रपञ्चस्य भेदः अपि अस्ति अभेदोऽपि अस्ति इति उभयमपि श्रुतावेव उक्तम्। ऐतदाज्ञमिदं सर्वम् इत्यपि वदति। यः पृथिव्यां तिष्ठन् इत्यादिना भेदमपि उपपादयति। श्रुतिरेव भेदाभेदयोः द्वयोः प्रतिपादनं करोति इति कृत्वा प्रपञ्च ब्रह्मणोः भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः स्वाभाविकत्वादेव हेतोः श्रुतिः भेदमपि उपपादयति अभेदमपि उपपादयति इति तेषाम् अभिप्रायः। अतः भेदाभेदौ उभौ अपि स्वाभाविकावेव। एते शाङ्कराः अभेदमेव वदन्ति, भेदः कल्पितः भ्रमरूपः इति। उभयमपि कल्पितं नास्ति, उभयमपि स्वाभाविकम् इति एते। वयं तु भेदः स्वाभाविकः अभेदः भ्रमरूपः इति न वदामः, कल्पितः इत्यपि न वदामः। अभेदः अपि शक्यः इति वदामः। स च अभेदः शरीरशरीरिभावनिबन्धनः इति वदामः। परन्तु ते अभेदः स्वाभाविकः इति वदन्ति शाङ्कराः, भेदः अभेदः इति उभौ अपि स्वाभाविकौ इति वदन्ति एते यादवप्रकाशीयाः। भेदः स्वाभाविकः अभेदः औपाधिकः इत्येवं रूपेण उपपादयन्ति भास्कराः। अतः एतेषां त्रयाणां मध्ये विद्यमानं भेदम् अवगच्छामः चेदेव वयं स्पष्टरूपेण एतस्मिन् मते विद्यमानं दोषम् अवगन्तुं शक्नुमः। अथवा किमर्थं तन्मतं नाङ्गीक्रियते अस्माभिः इति विवेचनं कर्तुं शक्नुमः पूर्वाचार्यैः उक्तरीत्या। अतः एतेषाम् अभिप्रायं प्रथमं दर्शयन्ति। भेदवत् अभेदस्य च अभ्युपगमात्। कुत्र? यादवप्रकाशमते तृतीये पक्षे। जीवब्रह्मणोः अथवा प्रपञ्चब्रह्मणोः भेदोऽस्ति, यतो हि श्रुतिर्वक्ति।
तद्वत् अभेदोऽपि वर्तते। कुतः? श्रुतावेव अभ्युपगमात्। श्रुतौ अभ्युपगम्यते इति तु एते शाङ्कराः स्वपक्षप्रतिपादनवेलायां स्पष्टरूपेण उपापादयन्। अतः तस्य च तद्भावात् सौभरिभेदवत् स्वावतारभेदवच्च सर्वस्य ईश्वरभेदत्वात् सर्वे जीवगताः दोषाः तस्यैव स्युः। भेदाभेदस्य अभ्युपगमात् तस्य भेदाभेदस्य तद्भावात्। स च भेदाभेदः भेदः एवञ्च अभेदः उभौ अपि तस्य भावः। नाम परमात्मनः एव भावः। सः परमात्मना एव स्वतः भेदरूपेण भवति, स्वतः अभेदरूपेणापि भवति। अतः भेदोऽपि तस्य भावः, अभेदोऽपि तस्य भावः। तस्य भावः, तस्य स्वभावः। भेदोऽपि तस्मिन्नेव विद्यमानः, अभेदोऽपि तस्मिन्नेव विद्यमानः। अतः श्रुतिः भेदमपि उपवर्णयति, अभेदमपि उपवर्णयति। तर्हि भेदः इति उच्यते चेत् अभेदः स्वाभाविकः इति वक्तुं कथं शक्यते? अभेदः स्वाभाविकः इति चेत् भेदः अपि स्वाभाविकः इति कथं वक्तुं शक्यते इति कदाचित् सन्देहः स्यात्। अतः उपपादयन्ति। तस्य च तद्भावात्, परमपुरुषस्य भावात्, परमपुरुषस्यैव भावः सः, स्वस्यैव भावः। तदानीं परमात्मनः एव यथा अवतारादिषु भावः भवति, एवं सौभरिवृत्तान्तमपि वयं जानीमः। सः जन्मान्तरादिकं निरीक्ष्य अनुभूयमानं सुखदुःखादिकं निखिलमपि अस्मिन्नेव जन्मनि विभिन्नदेहादिकं प्राप्य अनुभवमकरोत्। एक एव जीवः विभिन्नभावेन भूत्वा सुखदुःखादिकम् अस्मिन्नेव जन्मनि स्वकीयं निखिलमपि अनुभूय मुक्तः अभवत्। एवं परमात्मापि स्वीयेनैव भावेन मत्स्य कूर्म वराह नारसिंह रामकृष्णादिरूपेण अवतारं प्राप्नोति। स च तस्यैव भावः खलु। परमपुरुषः एव शिष्टसंरक्षणार्थं दुष्टशिक्षणार्थं च विभवरूपेण अवतरति। सः कः इति चेत् स एव, तस्यैव भावः अयम्। तस्यैव भावः इति उच्यते चेदपि कृष्णरूपेण रामरूपेणापि तस्यैव भावः, परमपुरुषस्यैव भावः। परन्तु परमपुरुषः रामकृष्णादिरूपेण अवतारं प्राप्नोति, मत्स्यकूर्मादिरूपेण अवतारं प्राप्नोति, परन्तु तस्यैव अयं भावः। तथापि
तत्तदवतारवेलायां यद्यद् सुखदुःखादिकं निखिलमपि अनुभोक्तव्यं तदनुभवत्येव। तदनुगुणत्वेन रूपेण संकुचित भिन्न भिन्न शरीरादिकमपि अवाप्नोत्येव। कीटादिरूपेण सरीसृपादिरूपेण तिर्यक्जन्तुरूपेण अन्यान्यप्राणिरूपेणापि सः स्वकीयं रूपं प्राप्नोति। एवं सौभरिः अपि विभिन्न जन्म जन्मान्तरादिकं यत् अवाप्य अनुभोक्तव्यं तत्सर्वम् इदानीमेव अस्मिन्नेव जन्मनि भिन्न भिन्न शरीरं प्राप्य अनुभवति। तस्यैव सः भावः तथापि भिन्न भिन्न शरीररूपेण तु विकारः भवत्येव। आकारान्तररूपेण स्थितिः, मत्स्यकूर्मादिरूपेण अवस्थानं, रामकृष्णादिरूपेण स्थितिः भवत्येव खलु। सौभरेः भिन्न भिन्न रूपेण भवति चेदपि तत्तत् शरीरसम्बन्धेन तत्तत् जन्मसम्बन्धेन तत्तत् स्वरूपसम्बन्धेन च विद्यमानाः गुणसुखदुःखादयः तस्मिन् भवन्ति। अत एव खलु सः एक एव आत्मा जीवः भिन्न भिन्न सुखदुःखादिकं तत्र अनुभवति। एवं एक एव परमात्मा रामकृष्णादिरूपेण यशोदावत्सलरूपेण दशरथात्मजरूपेण भिन्न भिन्न रीत्या अवतारं प्राप्नोति, भिन्न भिन्न स्वरूपेणापि भवति। एकत्र धनुर्धारी, अपरत्र वेणुगानविशारदः, अन्यत्र तु सः हलायुधः भवति। एवं भिन्न भिन्न रूपेण भवति सः। तद्गताः जीवगताः सौभरिः चेत्, परमात्मा चेत् तत्र आत्मा परमात्मा तद्गताः एतत् शरीरादिसम्बन्धेन तस्य दोषसम्बन्धः अनिवार्यरूपेण भवत्येव खलु। सर्वस्य ईश्वरभेदत्वात् स्वावतारभेदवच्च सर्वस्य ईश्वरभेदत्वात् भेदः अस्ति। तद्गताः दोषाः तद्गताः आकारान्तरादयः तस्मिन् भवन्त्येव खलु। अतः जीवगताः दोषाः तस्यैव भवेयुः। यदि परमपुरुषः एव तस्यैव भावः अयं जीवः, तस्यैव भावः अयं घटपटादयः, तस्यैव भावः अयं तरुवृक्षगुल्मादयः प्रपञ्चादयः, प्रपञ्चः तस्यैव भावः इति चेत् प्रपञ्चगत विकाराद्याधारेण विद्यमानाः दोषाः परमपुरुषे एव भवन्ति। परमपुरुषस्यैव जीवभावः इति चेत् जीवगताः दोषाः अपि परमपुरुषे भवन्ति। अतः भेदवत् अभेदोऽपि स्वाभाविकः इत्यङ्गीकारे इतोऽप्यतिशायितः दोषः नाम आत्मनि तस्मिन् जीवगताः अस्मासु विद्यमानाः दोषाः सर्वे अपि भवन्त्येव इत्यभिप्रायः। तस्यैव स्युः। तस्य व्याख्यानं स्वयमेव कर्तुमपि उद्युक्तः भवति आचार्यः। एतदुक्तं भवति इत्यादिना। ईश्वरः स्वरूपेण इव सुरनरतिर्यक्स्थावरादिभेदेन अवस्थितः।
ईश्वरः एव प्रपञ्चरूपेण वर्तते। कथं? सुर नर तिर्यक् स्थावरादिरूपेण प्रपञ्चरूपेण इत्यर्थः। ईश्वर एव स्वभावतः एव प्रपञ्चरूपेण वर्तते इति चेत् स्वाभाविकः अयम् इति चेत् तस्मिन् स्वभावे एव एतेषां दोषाणां सम्बन्धः भवति। अतः अभेदः अपि स्वाभाविकः इत्येवं रूपेण उच्यते चेत् ततोपि अधिकतरः दोषः परमपुरुषे। अतः स्पष्टयन्ति तदात्मकत्ववर्णनं क्रियते चेत् तथा सति एकमृत्पिण्डारब्धघटशरावादिगतानि उदकाहरणादीनि सर्वकार्याणि यथा तस्यैव भवन्ति। पश्यन्तु, मृत्पिण्डेन घटशरावादयः भवन्ति। मृत्पिण्डेन एकेनैव घटः अपि भवति, शरावोऽपि भवति, सर्वोऽपि भवति। तदानीं घटशरावादिकं मृत्पिण्डेनैव भवति इति चेत् घटशरावादिरूपेण भिन्नभिन्न आकारः भवति। घटेन जलाहरणं क्रियते, शरावेण होमद्रव्यस्य स्थापनं क्रियते। तर्हि एकैकमपि एकैकं कार्यं करोति, एकैकस्मिन्नपि एकैकः आकारविशेषः भवति। अतः यदि मृत्पिण्डस्य घटशरावादिरूपेण अवस्थानं मृत्पिण्डस्य स्वभावः, तदानीं मृत्पिण्डगताः विकारादयः अपि घटशरावादिगताः विकारादयः अपि मृत्पिण्डस्यैव स्वभावः इति स्यात्। तदानीं मृत्पिण्डस्यैव स्वभावः इति चेत् मृत्पिण्डे एव घटशरावादयः वर्तन्ते इति। अतः एव घटमपि आलोक्य मृदयं घटः इत्येवं रूपेण उच्यते। पटमपि शरावमपि आलोक्य मृदयं शरावः इत्येवं रूपेणापि उच्यते। तदानीं मृत्पिण्डादिगताः विकारादयः तस्मिन् घटशरावादिगताः विकारादयः मृत्पिण्डे भवन्ति। एवं परमात्मा एव देवतिर्यक्स्थावरादिरूपेण भवति इति चेत् देवतिर्यक्स्थावरादिषु विद्यमानाः एते दोषाः विकारादयः सर्वेपि परमात्मनि अपि स्वभावतः एव वर्तन्ते इति वक्तव्यं भवति। यदि अयं स्वाभाविकः तदानीं एषः क्लेशः। अतः वदन्ति मृत्पिण्ड आरब्धघटशरावादिगतानि उदकाहरणादीनि सर्वकार्याणि यथा तस्यैव भवन्ति मृत्पिण्डस्यैव भवन्ति। एवं सर्वजीवगतसुखदुःखादि सर्वम् ईश्वरगतमेव स्यात्। सुखदुःखादिकं सर्वमपि, यतोहि एषः देवतिर्यङ्मनुष्यस्थावरादिरूपेण भवति। देवतिर्यङ्मनुष्यस्थावरेषु विद्यमानाः सर्वेपि दोषाः विकारादयः, स्वभावेपि विकारः, कुत्रचित् स्वरूपेपि विकारः, सः सर्वोऽपि तस्मिन् परमात्मनि एव। यतोहि परमात्मा एव स्वभावतः एवं विकारं प्राप्तवान् इति वक्तव्यं भवति। अस्माकं तु एवं नास्ति। परमात्मा निर्विकारः, सः विकारं न प्राप्नोति। तदीयं शरीरं सः, अत एव वयं प्रपञ्चब्रह्मणोः शरीरशरीरभावम् अङ्गीकुर्मः। तदीयं शरीरमेव विकारं प्राप्नोति। परमपुरुषस्य शरीररूपेण वर्तते चेतनः जीवः, परमपुरुषस्य शरीररूपेण वर्तते अचेतनम्। अतः चेतनांशः अचेतनांशः इति अंशद्वयं परमात्मनः सर्वमहाचेतनस्य परमात्मनः शरीरं। परमात्मा प्रपञ्चरूपेण भवति इति चेत् भवति परमात्मशरीरे एव विकारः। परमात्मशरीरभूतः चेतनः विकारं प्राप्नोति, तदीयस्वभावे विकारो भवति। यतोहि
जीवस्य भौतिकं किमपि स्वरूपं नास्ति विकारो भवति इति वक्तुं। मृदस्ति, मृदः भौतिकः विकारः भवति। एवं जीवस्य विकारः चेत् जीवस्वभावे विकारः संकोचविकासादिकं ज्ञानादिषु। एवं परमात्मा एव प्रपञ्चरूपेण भवति, घटजलावादिरूपेण भवति, पर्वतमहीधरादिरूपेण भवति। तत्र स्वरूपे विकारः भवति, नाम तदीय अचेतनांशः विस्तारं प्राप्नोति। अतः विकारः शरीरगतः। शरीरी परमात्मा तो कदापि विकारं न प्राप्नोति। सः निर्विकारः, यथा आसीत् तथैव भवति, साक्षीरूपेण भवति। एतस्य अन्तः प्रविश्य नियन्त्ररूपेण भवति, नियामकरूपेण भवति, ईश्वररूपेण भवति। अतः सर्वचेतनस्यापि सर्व अचेतनस्यापि अयं परमात्मा अंतर्यामी नियामकः, अन्तः प्रविष्टः शास्ता जनानां सर्वात्मा। एतस्यैव आत्मा तस्य न इति नास्ति, सर्वस्यापि अयमात्मा। तदेव एतदीयम् अघटितघटनासामर्थ्यं। जीवः तु एकस्यैव आत्मा भवितुमर्हति, परन्तु परमात्मा सर्वस्यापि आत्मा। अतः अस्मन्मते तादृशदोषस्य कृते अवकाशो नास्ति। एतन्मते स्वाभाविकः एव अयं भेदः अभेदश्च इत्युक्तत्वात् प्रपञ्चरूपेण अवस्थानमपि स्वाभाविकं तस्य, तस्मिन्नेव विकारो भवति। स्वभावः तस्मिन् स्वभावे स्वस्य भावे एव विकारः। स्वस्य भावे एव जीवे इति जीवांशे इति वदामः चेत् तदानीं जीवांशः तस्यैव भावः इति चेत् तस्मिन् विकारः। जीवांशः तस्य विशेषणरूपेण विद्यमानः तस्मात् भिन्नः इत्यङ्गीक्रियते चेत् तदानीं शरीरे विकारः इति वक्तुं शक्यते। शरीरिणि परमात्मनि विकारो नास्ति इत्यपि प्रतिपादयितुं शक्यते। अतः स्पष्टयन्ति सर्वकार्याणि यथा तस्यैव भवन्ति एवं सर्वजीवगत सुखदुःखादि सर्वम् ईश्वरगतमेव स्यात्। घटकरकादि संस्थान उपयुक्तमृद्रव्यं, घट शरावः करकः इत्यादि यथा कार्यान्तर अनन्वितम् एकमेव सुरपशुमनुजादि जीवत्व अनुपयुक्तेश्वरः, जीवत्वानुपयुक्त ईश्वरः सर्वज्ञः सत्यसंकल्पत्वादि कल्याण गुणाकरः इति चेत् घटो भवति, घटेन जलाहरणं भवति, किं तर्हि शरावेण भवति वा? न। एवं तस्य तु विकारं प्राप्तस्य तु व्यवस्था वर्तते। एकस्मिन्नेव कार्ये भवति, अन्यस्मिन् कार्ये न भवति इति तु व्यवस्था अस्ति खलु तत्रापि। एवं परमात्मापि सुर पशु नर इत्यादि रूपेण भवति। सुरेण यद्भवति तत् नरेण न भवति, नरेण यद्भवति तत् पशुना न भवति, पशोः पशुना यद्भवति तत् पक्षिणा न भवति, येभिः यद्भवति तत् पर्वतमहीधरादिना न भवति। अतः तत्रापि तत्तत्कार्यव्यवस्था इति तु अस्त्येव खलु। जलाहरणं घटस्यैव भित्तिकारूपेणापि विकारं प्राप्नोति। भित्तिकया किं जलाहरणं शक्यं नास्ति। एवं तु व्यवस्था अस्त्येव खलु अत्रापि।
अतः स्पष्टयन्ति सुर नर पशु पशुजा मनुजादि जीवत्व अनुपयुक्तेश्वरः सर्वज्ञः सत्यसंकल्पत्वादि कल्याणगुणाकरः। सुररूपेण नररूपेण पशुरूपेण मनुजादिरूपेण भवति। सुररूपेण विद्यमानः सुरः एव, असुररूपेण न भवति सः। एवं विद्यमानः सः ईश्वरः सर्वज्ञः सत्यसंकल्पः इति किमर्थं न वक्तुं शक्यते? सत्यं स एव ईश्वरः एकांशेन। तदानीं किं भवति? एकेन अंशेन सः परमात्मा विकारेण भवति, एकेन अंशेन सः परमात्मा विकारेण न भवति। घटेपि अस्ति, शरावेपि अस्ति। शरावेण जलाहरणं, घटेन जलाहरणं, शरावेण न। सुरादिषु अपि एवमेव व्यवस्था अस्ति, सुरनरतिर्यगादिषु अपि। एवं सर्वत्रापि परमात्मा अस्ति, ईश्वरः वर्तते। ईश्वरः एव स्वभावतः प्रपञ्चरूपेण विकारं प्राप्नोति, परन्तु विकारः घटादिष्वेव। तत्र यः ईश्वरांशः वर्तते तत्र विकारो नास्ति इति वक्तुं शक्यते खलु तत्रैव। अतः घटशरावादिकार्येषु अनुपयुक्तः ईश्वरः। प्रपञ्चरूपेण विकारादिकं यः न प्राप्तवान्, विकारेषु अनुपयुक्तः ईश्वरः सः। विकारः एतस्मिन् प्रपञ्चे वर्तते, विकारे उपयुक्तः नास्ति सः। एवं रूपेण विद्यमानः यो अस्ति स एव ईश्वरः। सः ईश्वरः सर्वज्ञः, सः ईश्वरः सत्यसंकल्पः, सः ईश्वरः कल्याणगुणाकरः, अनुपयुक्तेश्वरः इत्येवं रूपेण वदामः। तदानीम् एक एव ईश्वरः स्वभावेन पूर्णरूपेण एवं परिणामं प्राप्तवान्। तस्य एकांशेन सुखम् एकांशेन दुःखम् इति भवति। एकांशेन ईश्वरः सः सर्वज्ञः सत्यसंकल्पः समस्तकल्याणगुणाकरः, अन्यांशेन सुरनरतिर्यक्स्थावरादिरूपेण भिन्न भिन्न आकारेण भवति। भिन्न भिन्न सुख दुःखादिनापि आविष्टो भवति। तो स्वभावतः एव परिणाम प्राप्त परिणते एकस्मिन्नेव एकांशेन सुखदुःखादिकम् एकांशेन सत्य सर्वज्ञत्वादिकं कल्याणगुणाकरत्वादिकम् इति भवति। तत्तु अंशांशिभावरूपेण अपि भवति, अपि न वक्तुं शक्यते। एकः भागः इत्येव वक्तव्यम्। तदानीम् एकस्मिन्नेव शरीरे एकभागे दुःखम् एकभागे सुखम् इति भवति। एकस्मिन्नेव परमपुरुषस्य स्वरूपे, स्वशरीरे इत्यपि वक्तुं न शक्यते। परमपुरुषस्य स्वरूपे तो हि भेदः अभेदः उभयमपि स्वाभाविकः इत्येव खलु उच्यते। अभेदोऽपि स्वाभाविकः इत्येव खलु उच्यते। स्वाभाविकः सन्नपि सः परमात्मा समस्तकल्याणगुणाकरः एकांशेन एकभागेन। तदानीम् एकस्मिन्नेव शरीरे एक हस्ते सुखम् अपरहस्ते दुःखम् इति यथा लोके उच्यते तथा भवेत्। एकस्मिन् हस्ते चन्दनादिलेपनं स्वर्णालङ्कारः, अन्यस्मिन् हस्ते पूर्णरूपेण कर्तनं रक्तादिपातनं छेदः, अन्यत् किमपि दुःखादिकं दाहादिकं वा तदुभयम् एकस्मिन्नेव शरीरे भवति चेत् किं भवति? अनुभवः कस्य भवति? एतस्य कृते एव भवति। एकस्यैव आत्मा, एक एव आत्मा
तस्य एकांशेन सुखम एकांशेन दुःखम, एकहस्तेन दुःखम एकहस्तेन सुखम तदुभयोपि कस्य भवति? एतस्य कृते एव भवति। तर्हि सुखं दुःखम् उभयोपि एकस्यैव अभवत् खलु। एवं परमपुरुषे एव एकांशेन सर्वज्ञत्वं, सत्यसङ्कल्पत्वं, कल्याणगुणाकरत्वम्, ईश्वरत्वम्, अपरांशेन प्रपञ्च नानाविधप्रपञ्चरूपेण विद्यमान भेदाधारेण विद्यमान सुर नर तिर्यगादि सम्बन्धेन दुःखम्, तिर्यगादिस्वरूपेण दुःखम् इति अन्यांशेन दुःखम् इति यत् लोके वर्तते तद्वदेव भवेदत्रापि। अतः तदपि वक्तुं न शक्यते इत्यभिप्रायेणैव दर्शयति। यद्भवद्भिरुक्तं तत् सत्यं। जीवत्व अनुपयुक्तभागः, जीव अनुपयुक्तभागः ईश्वरः इति। तदानीं किं भवति? स एव ईश्वरः एकांशेन कल्याणगुणाकरः, स एव अन्येन अंशेन हेयगुणाकरः इत्युक्तं। द्वयोः अंशयोः ईश्वरत्वाविशेषात्। अंशद्वयमपि ईश्वरमेव खलु। नाम प्रपञ्चोऽपि ईश्वरः, प्रपञ्चात् भिन्नरूपेण विद्यमानोऽपि ईश्वरः। अंशद्वयं द्वावंशौ व्यवस्थितौ इति चेत् कस्तेन लाभः? परमपुरुषे एव अंशद्वयम् एकांशेन सुखम् एकांशेन दुःखम् इति चेत् तेन लाभः कः? एकस्यैव एकांशेन नित्यदुःखत्वं दुःखित्वम्, एकस्यैव एकांशेन नित्यसुखत्वं नित्यदुःखत्वम्। एतत्तु सर्वथा ईश्वराय न कल्पते, अस्मत्कृते भवति। अस्मत्कृते सम्पूर्णे जीवने एकांशेन सुखम् एकांशेन दुःखं भवति। कदाचित् बह्वंशेन सुखं बह्वंशेन दुःखम्, अल्पांशेन दुःखं भवति। कदाचित् बह्वंशेन दुःखम् अल्पांशेन सुखं भवति। केषाञ्चित् कृते उभयमपि समानं भवति। तत्तु अस्मत्कृते। परन्तु परमात्मापि एतादृशः इत्येव भवेत्। स्वाभाविकः उभयं तत् एवं रूपेण प्रपञ्चरूपेण अवस्थानमित्युच्यते चेत् तर्हि सः ईश्वर एव न स्यात्। अस्मदपेक्षया सर्वथा भिन्नः, अस्मदपेक्षया सर्वथा समस्तकल्याणगुणाकरः भवति चेदेव, हेयप्रतिभटः भवति चेदेव सः ईश्वरः। हेयस्य ईषदपि सम्बन्धो न भवेत्। अतः वदन्ति एकस्यैव ईश्वरस्य एकांशेन नित्यदुःखित्वम् अंशान्तरेण सुखित्वमपि, नाम नित्यसुखित्वमपि इति न ईश्वरत्वाय कल्पते। यथा कथम् इति चेत् यथा अस्मत्कृते इत्यर्थः। तदर्थम् एकं दृष्टान्तमेव दर्शयन्ति। देवदत्तस्य एकस्य हस्ते चन्दनपङ्कानुलेपः केयूरकटक अङ्गुलीयादिकं तस्यैव अन्यस्मिन् हस्ते मुद्गराभिघातः, नाम किमपि कठिन आयुधादिना आघातादिकं कृत्वा तस्मात् रक्तपातादिकं भवेत्, नाम वेदनाशतम् अनुभवति सः। अथवा अनलप्रवेशः, नाम अग्निसंस्पर्शः एकस्मिन् हस्ते, तेन एकांशेन एकहस्तेन सुखम् एकहस्तेन दुःखम्। तदानीं तु
एकहस्तेन अनुभूयमानं सुखमपि अनुभवाय न भवति, यतोहि दुःखाधिक्यम् अपरस्मिन् हस्ते। तद्भवतु नाम सुखं दुःखम् उभयमपि इत्यर्थः। तत्तु अस्मत्कृते भवति, तदानीम् ईश्वरः अस्मत्सदृशः एव स्यात्। अतः तद्वदेव ईश्वरस्य स्यात्, नाम देवदत्तादिवदेव अस्मदादिवदेव ईश्वरस्यापि स्यात् इति अयं पक्षः, नाम भेदाभेदः स्वाभाविकः इत्येवं रूपेण उच्यमानः यादवप्रकाशपक्षः। योऽयम् अभेदः स्वाभाविकः इत्येवं रूपेण उच्यमानः शाङ्करपक्षो वर्तते, तस्मात् पक्षादपि अयं पक्षः पापीयान् पक्षः, नाम सर्वथा हेयः पक्षः। ते तु यथा कथञ्चित् परमपुरुषे परमात्मनि अभेदमेव अङ्गीकुर्वन्ति, तदेव स्वाभाविकमिति वदन्ति। भेदः स्वाभाविकः नास्ति, भ्रमः इति तु वदन्ति, अविद्यापरिकल्पितमिति वदन्ति। अन्ये तु ते भास्कराः उपाधिपरिकल्पितमित्येवं रूपेण वदन्ति। एते भेदमपि स्वाभाविकमिति स्वीकृत्य ब्रह्मणि एव स्वभावतः एव दुःखम् इत्याकारकं सततं भवति, नित्यरूपेण भवति इत्युपपादितं भवति इत्यभिप्रायः। ब्रह्माज्ञानपक्षादपि पापीयानयं भेदाभेदः पक्षः। कुतः? एतेषां तु अविद्यातिरोधानं यदा भवति शाङ्कराणां पक्षे, तदनन्तरं तु एतत् परं ब्रह्म नित्यसुखी भवति। अविद्यापरिकल्पितमित्युक्तत्वात्, उपाधिपरिकल्पितमित्युक्तत्वात् भास्करपक्षे। इदानीं भेदोऽपि स्वाभाविकः भेदोऽपि स्वाभाविकः इत्येवं रूपेण उपपादनात् इदं नित्यदुःखित्वम् इत्याकारकं स्वभावसहजमित्युक्तत्वात्, स्वभावसहजो इदं दुःखं परमार्थतः परमपुरुषे वर्तते एव। अतः पारमार्थिकत्वात् एतस्य कृते एतत् सर्वथा दुस्त्यजं भवति। अतः अयं पक्षः ब्रह्माज्ञानपक्षादपि पापीयान्, ब्रह्मणि एव अज्ञानम् अविद्यां ये परम् अङ्गीकुर्वन्ति शाङ्करादयः, उपाधिमङ्गीकुर्वन्ति एते भास्करादयः, तेषाम् अपेक्षयापि अयं पक्षः सर्वथा हेयः भवति इत्यभिप्रायः। कैसे अंजुमा केवलं तावदेव संसारिणः लोके देवतिर्यं मनुष्यस्थावरादिरूपेण अनन्ताः जीवाः, अनन्तजीवरूपेण परमात्मा एव स्वभावतः एव भेदरूपेण वर्तते, भिन्नरूपेण वर्तते।
भिन्नभिन्नरूपेण स्वभावतः एव वर्तते इति चेत् एतद् दुःखसम्बन्धोऽपि एतस्य कृते नित्यरूपेण भवति इत्यभिप्रायः। जीवानामपि अनन्तत्वात् एतस्य दुःखसम्बन्धोऽपि सर्वदा कदापि न गच्छत्येव। तेषां तु अविद्या तिरोधानं भवति चेत् सर्वं गच्छति। एतेषां तु मध्ये किमपि अविद्या उपाधिः इति कल्पितमपि नास्ति, किमपि अङ्गीकृतमपि नास्ति, उभयमपि स्वाभाविकम् इत्येवं रूपेणैव अङ्गीकृतं। तदानीं भेदस्यापि सर्वथा स्वाभाविकत्वात् एवं रूपेणैव विद्यमानत्वात् जीवानामपि अनन्तत्वात् जीवानामपि नित्यत्वात् अनन्तत्वात् एतद् दुःखसम्बन्धः भेदसम्बन्धः दुःखसम्बन्धः अनन्तरूपेण विद्यमानत्वम् अनन्तदुःखसम्बन्धः परमपुरुषस्य कृते नित्यमेव भवति। कदापि एषः एतस्मात् विमुक्तः इत्यपि न भवति। अविद्यातिरोधानेन ब्रह्मैव बद्धं ब्रह्मैव मुक्तं भवति इति तु ते वक्तुं शक्नुवन्ति। एतेषां कृते तत्तादृशस्यापि अविद्यमानत्वात् अकल्पितत्वात् अविद्या न कल्पिता उपाधिः न कल्पिता अतः स्वाभाविकः अयम्। अतः जीवादिरूपेण अवस्थानमपि परमपुरुषस्य स्वाभाविकं। जीवादिरूपेण अवस्थानं स्वाभाविकमिति चेत् जीवादिगतदोषाणां सम्बन्धोऽपि तस्य कृते स्वाभाविकमित्येव भवति, निरन्तरमित्येव भवति, पारमार्थिकमित्येव भवति। अतः स्पष्टयन्ति पारमार्थिकत्वात् इति। संसारिणाम् अनन्तत्वेन दुस्त्यजत्वात् दुस्तरत्वाच्च दुःखात् तरणमपि न भवितुमर्हति। तस्मात् विलक्षणोऽयं जीवांशः इति चेत् अयं जीवांशः विलक्षणः। दुस्त्यजः अयम् इति उच्यते चेत् सत्यं तदानीं तु मत्पक्षः एव आगन्तव्यः भवता। आगतोऽसि तर्हि मदीयं पन्थानं। सः परमपुरुषः तस्य कृते पारमार्थिकं तत्। अतः कथमपि एषः तस्मात् निवृत्तो न भवति तर्हि किं कर्तव्यं? तदानीं तु मत्पक्षः एव आगन्तव्यः। किं कर्तव्यम्? ईश्वरस्य स्वरूपेण तादात्म्यवर्णने स्यादयं दोषः। ईश्वरस्य स्वरूपेण तादात्म्यं न वक्तव्यं। परमपुरुषः यो वर्तते सः जीवस्य आत्मा भवति, स्वरूपेण आत्मा न। तस्य अयं तस्मादयं भिन्नः, परन्तु तच्छरीरत्वात् तदात्मा। यथा अहं जीवः एतस्मात् पाञ्चभौतिकात् देहात् भिन्नः अहं, तथापि एतस्य पाञ्चभौतिकस्य देहस्य अहम् आत्मा अस्मि। आत्मा अहं जीवः चेतनः, शरीरमिदम् अचेतनं। तद्वत् अयं चेतनः यो वर्तते जीवः, तस्यापि अयं परमात्मा आत्मा, परन्तु जीवात् सर्वथा भिन्नः। यतोहि जीवस्य स्वभावः स्वरूपम् अन्यत्, परमपुरुषस्य स्वभावः स्वरूपम् अन्यत्। यद्यपि जीवः परमात्मापि ज्ञानस्वरूपः, परन्तु स च अपरिमितज्ञानः। एषः तु किञ्चित् ज्ञानः। अतः यथा अचेतनम् इदं शरीरं जीवस्य शरीरं भवति, तथा इदम् अचेतनं शरीरम् अयं ज्ञानस्वरूपः जीवः इति उभयमपि परमपुरुषस्य शरीरं भवति। तदानीं यथा शरीरशरीरिभावेण तादात्म्यं मम एवञ्च एतस्य पाञ्चभौतिकस्य देहस्य वर्तते, तथा
परमात्मा एवञ्च जीवः एवम् अचेतनम् इदं शरीरम् इति द्वयोरपि तादात्म्यं भवति। अतः परमपुरुषः प्रपञ्चे विद्यमानानां सर्वेषामपि चेतनानां शरीरी, सर्वेषामपि अचेतनानां शरीरी। अतः परमात्मा प्रपञ्चशरीरः, प्रपञ्चः शरीरं यस्य सः प्रपञ्चशरीरः परमात्मा। अतः स्पष्टयन्ति जीवब्रह्मणोः अचिद्ब्रह्मणोः सर्वथा भेदसत्त्वेपि शरीरशरीरिभावकृत अभेदः वर्तते। तत् कारणावस्थायामपि भवति कार्यावस्थायामपि भवति। तत्तादृशशरीरशरीरिभावमेव श्रुतौ यः पृथिव्यां तिष्ठन् इत्यादिना असकृत् उपवर्णितम्। अतः स्पष्टयन्ति आगतोऽसि तर्हि मदीयं पन्थानम् ईश्वरस्य स्वरूपेण तादात्म्यवर्णने स्यादयन् दोषः। ईश्वरस्य स्वरूपेण तादात्म्यं न वक्तव्यं प्रपञ्चेन सह, तदानीमेव अयं दोषः। आत्मशरीरभावेन तादात्म्यम् उच्यते चेत् तदानीं दोषो न भवति। तादात्म्य आत्मशरीरभावेन तादात्म्य प्रतिपादने नाम शरीरशरीरभावेन तादात्म्य प्रतिपादने न कश्चित् दोषः। अपि तु गुण एव। यतोहि सम्पूर्णः प्रपञ्चः परमात्मनः गुणः भवति, विशेषणं भवति। सम्पूर्णः प्रपञ्चः परमात्मनः परमपुरुषस्य शरीरं विशेषणं। यथा मम शरीरमिदं तथा अयं प्रपञ्चः परमात्मशरीरम्। तदानीम् अयं महान् गुणः भवति। सर्वेपि चेतनाः परमात्मनः शरीरं, सर्वेपि अचेतनाः परमात्मनः शरीरं, तदपि कार्यावस्थायां कारणावस्थायाम् उभयत्रापि। कारणावस्थायाम् अयं परमात्मा तस्य शरीरं जीवः पूर्णरूपेण अणुस्वरूपेण तदीय अंशरूपेणैव यथा विकारः एव न भवेत्, अन्यभावः अपि न अवगन्तुं शक्तं भवेत्, तथा एकरूपेण भवति। कार्यावस्थायां तु विस्तृतशरीरः भवति। अतः इदं तत् एतत् एषः तत् अहम् इत्येवं रूपेण विविच्य अवगन्तुं शक्नोति। अतः उभयावस्थायामपि इदं पूर्णरूपेण शरीरमेव। अतः महानयं गुणगणः कस्य? ईश्वरस्य परमात्मनः। एवञ्च तत्त्वमसि अयमात्मा ब्रह्म इत्यादि सामानाधिकरण्यमपि रक्षितं भवति। अन्यथा सामानाधिकरण्यप्रतिपादनार्थं तत्र सर्वत्रापि लक्षणादिकम् अङ्गीकर्तव्यम्। तत्त्वमसि इत्यत्रापि लक्षण, यतोहि अभेदः एव स्वाभाविकः इत्युक्तः। परन्तु तत्त्वमसि इत्यस्ति खलु, तदानीं तु तत्र अहं पदस्य तत्र लक्षणा, त्वं पदस्य तत्र लक्षणा इत्येवं रूपेण लक्षणा परिकल्पनं कर्तव्यं भवति। तदपि उभयत्र लक्षणा परिकल्पनमपि कर्तव्यं भवति। अत्र तु एतत् सिद्धान्ते तु आत्मशरीरभावेन अभेदः परमपुरुषस्य इत्यङ्गीकारे।
एतादृशदोषप्रसक्तिः अपि न भवति। सामानाधिकरण्यमपि रक्षितं भवति। नाम सामानाधिकरण्यस्थलादिषु लक्षणापरिकल्पनादिकं न अपेक्षितं भवति। यथा मुख्यवृत्तं भवति इत्युक्तं। लक्षणावृत्तिः चेत् तदानीम् अमुख्यवृत्तिः। तस्य पदार्थस्य तत्र अर्थः, परन्तु तत्र लक्षणापरिकल्पनं क्रियते चेत् अमुख्यवृत्तिः भवति। लक्षणापरिकल्पनेन विनैव सामानाधिकरण्यस्थलेषु अन्वयः सुव्यक्तः भवति। अतः एतादृशः आस्माकीनः एव पक्षः आश्रयणीयः। एतस्मिन् पक्षे तु भेदाभेदं पक्षे महानयं दोषः सम्भवति इति विविच्य प्रतिपादनमकुर्वन्। सर्वत्रापि भेदाभेदः उच्यते खलु। भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः इति। तत्पक्षे विद्यमानदोषं पुनः उपपाद्य तद्वादस्य खण्डनम् अग्रे कृत्वा दर्शयन्ति। तत् अग्रिमे वर्गे आलोकयामः। अपि च एकस्य वस्तुनो हि भिन्नाभिन्नत्वम् इत्यादि। जय श्रीमन्नारायण।